ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ द्विपञ्चाशत्तमं दशकं ब्रह्मकृत वत्साप्रहारवर्णनम्। अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमनः स परोक्षभावं निन्द्येथ वत्सकगणान् प्रवितत्य मायाम्। वत्सानवीक्ष्य विवशे पशुपोत्करेतान् आनेतु काम इव धातृमतानुवर्ती। त्वं सामि भुक्तकबलो गतवांस्तदानीं भुक्तां स्थिरोधितसरोज भवकुमारान्। वत्सायि तस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरली गवलाधिरूपः प्राग्वद्विहृद्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ। त्वामेव गवलादिमयं तधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात्। जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूजयिति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिताश्च गावः। एवं प्रतिक्षणविजृम्भित हर्षभार निःशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किलवत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः। वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादिदृशः प्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुजयुजस् सजलाम्बुदाभान्। प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनान्नयनाभिरामान् लीलानिमीलितदृशस् सनकादियोगे व्यासे वितान् कमलभूर्भवतो ददर्श। नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य स